अथ श्री शिवरक्षा स्तोत्रं विनियोगः। ओम अस्य श्री शिवरक्षा स्तोत्र मंत्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता अनुष्टुप् छन्दः। श्री सदाशिव प्रीत्यर्थं शिवरक्षा स्तोत्र जपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरा। गंगाधरः शिरः पातो भालमर्धेन्दुशेखरा नयने मदनध्वंसे कर्णौ सर्पविभूषणः घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां शितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्ता शरणागतवत्सलः ऊरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षाम्यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथादिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरा। गंगाधरः शिरः पातो भालमर्धेन्दुशेखरा नयने मदनध्वंसे कर्णौ सर्पविभूषणः घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां शितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्ता शरणागतवत्सलः ऊरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षाम्यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथादिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् चरितं देवदेवस्य
महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरा गंगाधरः शिरः पातो भालमर्धेन्दुशेखरा नयने मदनध्वंसे कर्णौ सर्पविभूषणः घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां शितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्ता शरणागतवत्सलः ऊरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षाम्यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथादिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरा गंगाधरः शिरः पातो भालमर्धेन्दुशेखरा नयने मदनध्वंसे कर्णौ सर्पविभूषणः घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां शितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्ता शरणागतवत्सलः ऊरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षाम्यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथादिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरा गंगाधरः शिरः पातो भालमर्धेन्दुशेखरा नयने मदनध्वंसे कर्णौ सर्पविभूषणः
घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां शितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्ता शरणागतवत्सलः ऊरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षाम्यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथादिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरा गङ्गाधरः शिरः पातु भालमर्धेन्दुशेखरा नयने मदनध्वंसे कर्णौ सर्पविभूषणः घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां शितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्ता शरणागतवत्सलः ऊरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षाम्यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथादिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरा गङ्गाधरः शिरः पातु भालमर्धेन्दुशेखरा नयने मदनध्वंसे कर्णौ सर्पविभूषणः घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां शितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता
करौ पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः ऊरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षाम्यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथादिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरा गङ्गाधरः शिरः पातु भालमर्धेन्दुशेखरा नयने मदनध्वंसे कर्णौ सर्पविभूषणः घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां शितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः ऊरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षाम्यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथादिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरा गङ्गाधरः शिरः पातु भालमर्धेन्दुशेखरा नयने मदनध्वंसे कर्णौ सर्पविभूषणः घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां शितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः ऊरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः
चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षाम्यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् श्रीशिवरक्षास्तोत्रं श्रीशिवार्पणमस्तु। अथ सर्वरक्षाकरं श्रीशिवकवचं श्रीदेव्युवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं प्रासादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देवं यदि स्नेहोऽस्ति सम्प्रति। श्रीभगवानुवाच शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं च महेश्वरः पाञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतो मृत्युञ्जयस्त्रिबीजात्मा आयो रक्षतु मे सदा वटमूलसमासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वतः पातो षट्त्रिंशद्वर्णरूपधृक् द्वाविंशार्णात्मको रुद्रः कुक्षौ मे परिरक्षतो त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपे सर्वनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतो ओमित्याख्यो महाबीज स्वरूपस्त्रिपुरान्तकः सदा मां रणभूमौ तो रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणस्यां तत्पुरुषो अव्यान्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्य परिरक्षतो वामदेवः पश्चिमस्यां सदा मे परिरक्षतो उत्तरस्यां सदा पातो सद्यो जातः स्वरूपधृक् इत्थरक्षाकरं देवी कवचं देवदुर्लभं प्रातः काले पठेद्यस्तो सोऽभीष्टफलमाप्नुयात् पूजा काले पठेद्यस्तो साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वश्यास्तस्य न संशयः कवचं यस्तु शिरसि धारयेद्यदि मानवः करस्थास्तस्य देवेशे अणिमाद्यष्टसिद्धयः स्वर्णपत्रे त्विमां विद्यां शुक्लपट्टेन वेष्टितां राजतोदरसंविष्टां कृत्वा च धारये सुधीः सम्प्राप्य महतीं लक्ष्मी मन्त्रं च शिवरूपधृक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं योर्चयेद्गन्धपुष्पाद्यैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः। श्रीदेव्युवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं प्रासादाख्यस्य मन्त्रस्य
कवचं मे प्रकाशय सर्वरक्षाकरं देवं यदि स्नेहोऽस्ति सम्प्रति। श्रीभगवानुवाच शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं च महेश्वरः पाञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतो मृत्युञ्जयस्त्रिबीजात्मा आयो रक्षतु मे सदा वटमूलसमासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वतः पातो षट्त्रिंशद्वर्णरूपधृक् द्वाविंशार्णात्मको रुद्रः कुक्षौ मे परिरक्षतो त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपे सर्वनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतो ओमित्याख्यो महाबीज स्वरूपस्त्रिपुरान्तकः सदा मां रणभूमौ तु रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणस्यां तत्पुरुषो अव्यान्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्य परिरक्षतो वामदेवः पश्चिमस्यां सदा मे परिरक्षतो उत्तरस्यां सदा पातो सद्यो जातः स्वरूपधृक् इत्थरक्षाकरं देवी कवचं देवदुर्लभं प्रातः काले पठेद्यस्तो सोऽभीष्टफलमाप्नुयात् पूजाकाले पठेद्यस्तो साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वश्यास्तस्य न संशयः कवचं यस्तु शिरसि धारयेद्यदि मानवः करस्थास्तस्य देवेशे अणिमाद्यष्टसिद्धयः स्वर्णपत्रे त्विमां विद्यां शुक्लपट्टेन वेष्टितां राजतोदरसंविष्टां कृत्वा च धारये सुधीः सम्प्राप्य महतीं लक्ष्मी मन्त्रं च शिवरूपधृक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं योर्चयेद्गन्धपुष्पाद्यैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः श्रीदेव्युवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं प्रासादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देवं यदि स्नेहोऽस्ति सम्प्रति। श्रीभगवानुवाच शिरो मे सर्वदा पातो प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं च महेश्वरः पाञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतो मृत्युञ्जयस्त्रिबीजात्मा आयो रक्षतु मे सदा वटमूलसमासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वतः पातो षट्त्रिंशद्वर्णरूपधृक् द्वाविंशार्णात्मको रुद्रः कुक्षौ मे परिरक्षतो त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपे सर्वनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटरूपी महेश्वरः मार्तण्डभैरवो नित्यं
पादौ मे परिरक्षतु। ओमित्याख्यो महाबीज स्वरूपस्त्रिपुरान्तकः सदा मां रणभूमौ तु रक्षतु त्रिदशाधिपः। ऊर्ध्वमूर्धानमीशानो मम रक्षतु सर्वदा। दक्षिणस्यां तत्पुरुषो अव्यान्मे गिरिनायकः। अघोराख्यो महादेवः पूर्वस्य परिरक्षतो। वामदेवः पश्चिमस्यां सदा मे परिरक्षतो। उत्तरस्यां सदा पातो सद्यो जातः स्वरूपधृक्। इत्थरक्षाकरं देवी कवचं देवदुर्लभं। प्रातः काले पठेद्यस्तो सोऽभीष्टफलमाप्नुयात्। पूजाकाले पठेद्यस्तो साधको दक्षिणे भुजे। देवा मनुष्या गन्धर्वा वश्यास्तस्य न संशयः। कवचं यस्तु शिरसि धारयेद्यदि मानवः। करस्थास्तस्य देवेशे अणिमाद्यष्टसिद्धयः। स्वर्णपत्रे त्विमां विद्यां शुक्लपट्टेन वेष्टितां। राजतोदरसंविष्टां कृत्वा च धारये सुधीः। सम्प्राप्य महतीं लक्ष्मी मन्त्रं च शिवरूपधृक्। यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन। शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत्। अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे। तव स्नेहान् महादेवी कथितं कवचं शुभं। न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं। योर्चयेद्गन्धपुष्पाद्यैः कवचं मन्मुखोदितं। तेनार्चिता महादेवी सर्वे देवा न संशयः। श्रीदेव्युवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजितः। सर्वं मे कथितं देव कवचं न प्रकाशितं। प्रासादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय। सर्वरक्षाकरं देवं यदि स्नेहोऽस्ति सम्प्रति। श्रीभगवानुवाच शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः। षडक्षरस्वरूपो मे वदनं च महेश्वरः। पाञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतो। मृत्युञ्जयस्त्रिबीजात्मा आयो रक्षतु मे सदा। वटमूलसमासीनो दक्षिणामूर्तिरव्ययः। सदा मां सर्वतः पातो षट्त्रिंशद्वर्णरूपधृक्। द्वाविंशार्णात्मको रुद्रः कुक्षौ मे परिरक्षतो। त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा। चिन्तामणिर्बीजरूपे सर्वनारीश्वरो हरः। सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः। एकाक्षरस्वरूपात्मा कूटरूपी महेश्वरः। मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतो। ओमित्याख्यो महाबीज स्वरूपस्त्रिपुरान्तकः सदा मां रणभूमौ तु रक्षतु त्रिदशाधिपः। ऊर्ध्वमूर्धानमीशानो मम रक्षतु सर्वदा। दक्षिणस्यां तत्पुरुषो अव्यान्मे गिरिनायकः। अघोराख्यो महादेवः पूर्वस्य परिरक्षतो। वामदेवः पश्चिमस्यां सदा मे परिरक्षतो। उत्तरस्यां सदा पातो सद्यो जातः स्वरूपधृक्। इत्थरक्षाकरं देवी कवचं देवदुर्लभं। प्रातः काले पठेद्यस्तो सोऽभीष्टफलमाप्नुयात्। पूजाकाले पठेद्यस्तो साधको दक्षिणे भुजे। देवा मनुष्या गन्धर्वा वश्यास्तस्य न संशयः। कवचं यस्तु शिरसि धारयेद्यदि मानवः। करस्थास्तस्य देवेशे अणिमाद्यष्टसिद्धयः। स्वर्णपत्रे त्विमां विद्यां
शुक्लपट्टेन वेष्टितां राजतोदरसंविष्टां कृत्वा च धारये सुधीः सम्प्राप्य महतीं लक्ष्मी मन्त्रं च शिवरूपधृक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं योर्चयेद्गन्धपुष्पाद्यैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः। श्रीदेव्युवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं प्रासादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देवं यदि स्नेहोऽस्ति सम्प्रति। श्रीभगवानुवाच शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं च महेश्वरः पाञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतो मृत्युञ्जयस्त्रिबीजात्मा आयुरक्षतु मे सदा वटमूलसमासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वतः पातो षट्त्रिंशद्वर्णरूपधृक् द्वाविंशार्णात्मको रुद्रः कुक्षौ मे परिरक्षतो त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपे सर्वनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतो ओमित्याख्यो महाबीज स्वरूपस्त्रिपुरान्तकः सदा मां रणभूमौ तु रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणस्यां तत्पुरुषो अव्यान्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्य परिरक्षतो वामदेवः पश्चिमस्यां सदा मे परिरक्षतो उत्तरस्यां सदा पातो सद्यो जातः स्वरूपधृक् इत्थरक्षाकरं देवी कवचं देवदुर्लभं प्रातः काले पठेद्यस्तो सोऽभीष्टफलमाप्नुयात् पूजाकाले पठेद्यस्तो साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वश्यास्तस्य न संशयः कवचं यस्तु शिरसि धारयेद्यदि मानवः करस्थास्तस्य देवेशे अणिमाद्यष्टसिद्धयः स्वर्णपत्रे त्विमां विद्यां शुक्लपट्टेन वेष्टितां राजतोदरसंविष्टां कृत्वा च धारये सुधीः सम्प्राप्य महतीं लक्ष्मी मन्त्रं च शिवरूपधृक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं योर्चयेद्गन्धपुष्पाद्यैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः। श्रीदेव्युवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं प्रासादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देवं यदि स्नेहोऽस्ति सम्प्रति।
श्रीभगवानुवाच शिरो मे सर्वदा पातो प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं च महेश्वरः पाञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतो मृत्युञ्जयस्त्रिबीजात्मा आयुरक्षतु मे सदा वटमूलसमासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वतः पातो षट्त्रिंशद्वर्णरूपधृक् द्वाविंशार्णात्मको रुद्रः कुक्षौ मे परिरक्षतो त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपे सर्वनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतो ओमित्याख्यो महाबीज स्वरूपस्त्रिपुरान्तकः सदा मां रणभूमौ तो रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणस्यां तत्पुरुषो अव्यान्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्य परिरक्षतो वामदेवः पश्चिमस्यां सदा मे परिरक्षतो उत्तरस्यां सदा पातो सद्यो जातः स्वरूपधृक् इत्थरक्षाकरं देवी कवचं देवदुर्लभं प्रातः काले पठेद्यस्तो सोऽभीष्टफलमाप्नुयात् पूजाकाले पठेद्यस्तो साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वश्यास्तस्य न संशयः कवचं यस्तु शिरसि धारयेद्यदि मानवः करस्थास्तस्य देवेशे अणिमाद्यष्टसिद्धयः स्वर्णपत्रे त्विमां विद्यां शुक्लपट्टेन वेष्टितां राजतोदरसंविष्टां कृत्वा च धारये सुधीः सम्प्राप्य महतीं लक्ष्मी मन्त्रं च शिवरूपधृक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं योर्चयेद्गन्धपुष्पाद्यैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः श्रीदेव्युवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं प्रासादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देवं यदि स्नेहोऽस्ति सम्प्रति श्रीभगवानुवाच शिरो मे सर्वदा पातो प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं च महेश्वरः पाञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतो मृत्युञ्जयस्त्रिबीजात्मा आयुरक्षतु मे सदा वटमूलसमासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वतः पातो षट्त्रिंशद्वर्णरूपधृक् द्वाविंशार्णात्मको रुद्रः कुक्षौ मे परिरक्षतो त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपे सर्वनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतो ओमित्याख्यो महाबीज स्वरूपस्त्रिपुरान्तकः
सदा मां रणभूमौ तु रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणस्यां तत्पुरुषो अव्यान्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्य परिरक्षतो वामदेवः पश्चिमस्यां सदा मे परिरक्षतो उत्तरस्यां सदा पातो सद्यो जातः स्वरूपधृक् इत्थरक्षाकरं देवी कवचं देवदुर्लभं प्रातः काले पठेद्यस्तो सोऽभीष्टफलमाप्नुयात् पूजाकाले पठेद्यस्तो साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वश्यास्तस्य न संशयः कवचं यस्तु शिरसि धारयेद्यदि मानवः करस्थास्तस्य देवेशे अणिमाद्यष्टसिद्धयः स्वर्णपत्रे त्विमां विद्यां शुक्लपट्टेन वेष्टितां राजतोदरसंविष्टां कृत्वा च धारये सुधीः सम्प्राप्य महतीं लक्ष्मी मन्त्रं च शिवरूपधृक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं योर्चयेद्गन्धपुष्पाद्यैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः श्रीक्रियोड्डीशे महातन्त्रराजे देवेश्वर संवादे सर्वरक्षाकरं शिवकवचम् अथ दारिद्र्यदहन शिवस्तोत्रम् विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गङ्गाधराय गजराजविमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनामसुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चर्माम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात् श्रीक्रियोड्डीशे महातन्त्रराजे देवेश्वर संवादे सर्वरक्षाकरं शिवकवचम्
अथ दारिद्र्यदहन शिवस्तोत्रम्। विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय। गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गङ्गाधराय गजराजविमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय। भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनामसुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय। चर्माम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय। पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय। भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय। रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय। मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय। वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय। गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गङ्गाधराय गजराजविमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय। भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनामसुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय। चर्माम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय। पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय। भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय। रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय। मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय।
वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय। गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गङ्गाधराय गजराजविमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय। भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनामसुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय। चर्माम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय। पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय। भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय। रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय। मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय। वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय। गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गङ्गाधराय गजराजविमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय। भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनामसुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय। चर्माम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय। पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय। भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय। रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय।
मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय। वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। श्रीवसिष्ठविरचितं दारिद्र्यदहनशिवस्तोत्रम्।